श्री गणेशाय नमः। अध श्री महाविष्णु स्तोत्रम्। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृता देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारी कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णु ध्रुवीशाद्या जगद उत्पत्तिकारणा मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपायते नमः। जया कूपारदैत्यारी सूर्यकार्यसमर्पका अमृताप्तिकरीशाना कूर्मरूपायते नमः। जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपायते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृक्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दासरथे तुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महीं योषान् गुञ्जहार महाविभुः धर्मसंस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्तिनाशाय धृतां नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः। इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तु देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः। मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा। अलक्ष्मीः कालकर्णी च
नाक्रामेतद्गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगाः वातिकापैताः श्लेष्मशंभस्विनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तीनां स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान्नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र ऋणेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिं ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृता देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारी कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्या जगद उत्पत्तिकारणा मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जयाकूपारदैत्यारी सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलश्च शिरच्छेदपटीयसी श्रीमद्दासरथे तुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महीं योषान् उञ्जहार महाविभुः धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता
साष्टांगं विबुधर्षभा तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतत् गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगाः वातिकापैताः श्लेष्मशंभस्विनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कारुण्येव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिं ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृता देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारी कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्या जगद उत्पत्तिकारणा मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपारदैत्यारी सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणी दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसी श्रीमद्दासरथे तुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महीं योषान् उञ्जहार महाविभुः धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो
दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवायते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवायते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतत् गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगाः वातिकापैताः श्लेष्मशंभस्विनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र ऋणेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशा कपिम् ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृता देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारी कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्या जगद उत्पत्तिकारणा मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपारदैत्यारी सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं
बलिं चञ्चलयामाश तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलश्च शिरच्छेदपटीयसे श्रीमद्दासरथे तुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महीं योषान् उञ्जहार महाविभुः। धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्तिनाशाय धृतां नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः। इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तु देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः। मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेतत् गृहं सुरा। नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगाः वातिकापैताः श्लेष्मसम्भस्विनस्तथा। नाकालमरणं तस्य कदापि च भविष्यति। सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः। सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम्। एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं। नाशयामि न सन्देहश्चात्र ऋणेव च। एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिं। ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं। स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृता। देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा। दैत्यारी कामजनका सर्वकामफलप्रदा। महावराह गोविन्दा महायज्ञस्वरूपका। महाविष्णु ध्रुवेशाद्या जगद उत्पत्तिकारणा।
मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जया कूपारदैत्यारी सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः। जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यां ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलश्च शिरच्छेदपटीयसी श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महीं योषान् गुञ्जहार महाविभुः। धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः। इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तु देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः। मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेतत् गृहं सुरा। नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगाः वातिकापैताः श्लेष्मसम्भस्विनस्तथा। नाकालमरणं तस्य कदापि च भविष्यति। सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः। सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम्। एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं। नाशयामि न सन्देहश्चात्र कारुण्येव च
एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशा कपिम्। ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं। स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृता। देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा। दैत्यारी कामजनका सर्वकामफलप्रदा। महावराह गोविन्दा महायज्ञस्वरूपका। महाविष्णु ध्रुवेशाद्या जगद उत्पत्तिकारणा। मत्स्यावतारी वेदानाम् उद्धाराधाररूपका। सत्यव्रतधराधीशा मत्स्यरूपायते नमः। जया कूपारदैत्यारी सूर्यकार्यसमर्पका। अमृताप्तिकरेशाना कूर्मरूपायते नमः। जयादिदैत्यनाशार्थम् आदिसूकररूपधृक्। मह्योद्धारकृतोद्योगा कोलरूपायते नमः। नारसिंहं वपुः कृत्वा महादैत्यान् ददारयः। करजैर्वरधृताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं। बलिं चञ्चलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे। रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे। श्रीमद्दासरथे तुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः। भाराक्रान्तां महीं योषान् उञ्जहार महाविभुः। धर्मसंस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये। बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते। कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै। दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्तिनाशाय धृतां नारीजलात्मसु। रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं। प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभा। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः। उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा। भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तु देवा परमदुर्लभं। ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः। मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा। अलक्ष्मीः कालकर्णी च
नाक्रामेतद्गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगाः वातिकापैताः श्लेष्मशंभस्विनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तीनां स्तोत्रं सर्वार्धसाधकम् एतस्य पठनान्नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र ऋणेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशा कपिं ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृता देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारी कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्या जगद उत्पत्तिकारणा मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपारदैत्यारी सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसी श्रीमद्दासरथे तुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महीं योषां उञ्जहार महाविभुः धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्तिनाशाय धृतां नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता
साष्टाङ्गं विबुधर्षभा तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवा परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतत् गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगाः वातिकापैताः श्लेष्मशंभस्विनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कारुण्येव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिम्।